श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। श्रीलक्ष्मी नमस्तेस्तु विष्णुपत्नी नमोऽस्तु ते। धनं देहि जयं देहि पशुसम्पदा देहि मे नित्यकल्याणी। ॐ ह्रीं श्रीं ह्रीं श्रीमहालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। श्रीलक्ष्मी नमस्तेस्तु विष्णुपत्नी नमोऽस्तु ते। धनं देहि जयं देहि पशुसम्पदा देहि मे नित्यकल्याणी। ॐ ह्रीं श्रीं ह्रीं श्रीमहालक्ष्म्यै नमः।